ॐ एकचक्ररथो यस्य दिव्यगणगभूषित समे भवतु सुप्रीता पद्महस्तो दिवाकर। यै भगवान् सूर्य सप्ताश्वरथवाहन अनुकम्पया मां भक्त्या गृहाणं कुसुमाञ्जलि। नमः विरञ्चि रूपाय नमस्ते अघनाशिने नमः विष्णुस्वरूपाय नमस्ते विश्वचक्षुषे नमः महेशरूपाय सर्वानन्द विधायिने। पुष्पाञ्जलि मया दत्तं विश्वकल्याणहेतवे सप्ताश्वरथमारूढं सहस्रांशो दिवाकर। साम्बगुष्ठविनाशाय त्रैलोक्यलोचनं रवे उद्भवस्थितिसौहार्दं नमस्ते ज्योतिषां नाना उपचार सहितं गृहाणं कुसुमाञ्जलि नाना सुगन्ध पुष्पाणि यथा कालो भवानी च पुष्पाञ्जलि मया दत्तं गृहाणं कुसुमाञ्जलि। ॐ भूर्भुवस्व घूर्णिसूर्यमार्तण्ड प्रकाशादित्याय तव अभयपाद पद्मे भक्ति पुष्पाञ्जलि समर्पयामि।